हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधते वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषेदतु मयि क्षणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दहेतमनङ्गतन्त्रम् आकेकरस्थितकणीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः कालाम्बुजालिललितोरसिकैटभारेः दाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः वामान्तरे मुरजितस्थितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमादिनि मन्मथेन मय्यापतेत्तदिह मन्तरमीक्षणार्थम् मण्डालसञ्चमकरालय कन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुदाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिप्रवृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृतिश्च मम पुष्करविष्टरायाः शिवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै सृष्ट्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै सृष्ट्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुद्गोदधिजन्मभूम्यै नमो
नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु दारायण वल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु साङ्गायुधवल्लभायै नमोऽस्तु हेमै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु धात्र्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिदयाचितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि तद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये श्रीयत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसि जनयने सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्गस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीम् अशेषा लोकाधिनाथगृहिणीम् अमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानाम् प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवे मध्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्बोरुहपाणिपद्माम् सुवर्णवर्णां प्रणमामि लक्ष्मीम् कमलासनपाणिना ललाटे लिखितामक्षरपङ्क्तिमस्य जन्तोः परिमार्जयमातरङ्घ्रिनाथे धनिकद्वारनिवासदुःखदोग्रीम् अम्बोरुहं जन्मगृहं भवत्याः वक्षस्थले भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् सुवर्णिये स्तुतिभिरमुभिरन्वहम् त्रयीमयीं त्रिभुवनमातरं रमाम् गुणादिका गुरुतर भाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः सुवर्णधारा स्तोत्रं यश्शङ्कराचार्यनिर्मितम् त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरसमो भवेत्
त्रिसन्ध्यं यः पठेत् नित्यं स कुबेरसमो भवेत् त्रिसन्ध्यं यः पठेत् नित्यं स कुबेरसमो भवेत् हरिः ओम तत्सत् इति श्रीमच्छङ्कर भगवत्कृतं कनकधारास्तोत्रं सम्पूर्णम् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् हरिः ओम तत्सत् श्री महालक्ष्मी मातार्पणमस्तु श्री वैभव महालक्ष्मी मातार्पणमस्तु।